वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। तर्हि अस्माकम् इयं छन्दोऽलङ्कार प्रशिक्षण कार्यशाला ह्यः प्रभृति एव प्रचलति वर्तते। तर्हि अस्यां कार्यशालायां भवतां समेषां हार्दं स्वागतम्। तर्हि भवन्तः ह्यः एव छन्दविषये पठितवन्तः, छन्दपरिचयविषये पठितवन्तः। तर्हि तेषु छन्दस्सु एव केचन कानिचन छन्दांसि आदाय अधिकृत्य अद्य पाठः प्रचलिष्यति। तत्र इमानि छन्दांसि वर्तन्ते, यानि छन्दांसि अधिकृत्य अद्य वयम् अत्र पठिष्यामः। तत्र अनुष्टुप्, आर्या, गीतिः। गीति छन्दस्तु आर्यायाः एव एकम् अपरः भेदः वर्तते। तर्हि अनुष्टुप् तु प्रायः सर्वे जानन्ति एव। तद्विषये पुनरपि एकवारं चर्चां करिष्यामः, यतोहि ये अत्र विशिष्टाः सन्ति तेषां कृते पुनस्मारणं भविष्यति। ये च किञ्चित् ज्ञाः सन्ति तेषां कृते किञ्चित् ज्ञानं तत्र संयुक्तं भविष्यति। केचन च जनाः ये न जानन्ति तेषां कृते इदं प्रथमतया ज्ञानं भविष्यति। तर्हि इमानि छन्दांसि आदाय अद्य पाठः भविष्यति। तर्हि छन्दांसि द्विविधानि भवन्ति। तत्र वार्णिकछन्दांसि कानिचन वार्णिकछन्दांसि भवन्ति तथा च कानिचन मात्रिकछन्दांसि भवन्ति। वार्णिकमात्रिकयोः अयमेव भेदः वर्तते, यद् वर्णम् आश्रित्य यानि छन्दांसि भवन्ति तानि वार्णिकछन्दांसि उच्यन्ते। यानि च छन्दांसि मात्राम् अधिकृत्य भवन्ति तानि छन्दांसि मात्रिकछन्दांसि उच्यन्ते। यत्र वर्णगणना भवति सः तत् वार्णिकछन्दः भवति। यत्र च मात्रायाः गणना भवति तत् मात्रिकछन्दः भवति। तर्हि सामान्यरूपेण एतत् विवरणं वयं पठामः, प्रायः सर्वे जानन्ति एव। पुनरपि लघुवर्णाः ह्रस्वं लघु एकं व्याकरणसूत्रं वर्तते, ह्रस्वं लघु। ह्रस्व पदानि यानि भवन्ति यथा अ, इ, उ, रि, लृ, एते वर्णाः ह्रस्व पदेन उच्यन्ते। तस्यैव व्याकरणे लघु इति संज्ञा भवति। तर्हि लघुवर्णः यः भवति, यदि छन्दगणना क्रियते अथवा मात्रिकछन्दस्सु लघुवर्णस्य एकमात्रा भवति। यथा कुत्रचित् छन्दस्सु प्रयुक्तछन्दस्सु एते वर्णाः आगच्छन्ति अ, इ, उ, रि, लृ, तर्हि तस्य कृते एकमात्रा एव भवति। यत्र गुरुवर्णाः दीर्घं च तर्हि तस्य गुरुसंज्ञा भवति। दीर्घं च इति एकं सूत्रम् अस्ति व्याकरणे एव, तेन दीर्घवर्णानां गुरुसंज्ञा भवति। एते वर्णाः आ, इ, उ, रि, ए, ऐ, ओ, औ। तर्हि एते प्रायः नव वर्णाः सन्ति। एते सर्वे वर्णाः गुरुसंज्ञापदेन उच्यन्ते। क्षम्यताम्, अष्टौ वर्णाः सन्ति। तर्हि एते सर्वे वर्णाः गुरुवर्णाः सन्ति। एतस्य कृते छन्दनिर्माणकाले मात्राद्वयं भवति। तथा च संयोगे गुरु संयोगसंज्ञा भवति हलोऽनन्तरः संयोगः। व्यवधानरहितः यः हल् भवति, हल् इति व्यञ्जनं, तर्हि स्वररहितं यद् व्यञ्जनं भवति तस्य नाम संयोगः भवति व्याकरणे। तर्हि संयोगपरकः यः ह्रस्ववर्णः भवति तस्य गुरुसंज्ञा भवति। यथा अर्कः, अर्कः इति पदे अकारात् परं रेफः वर्तते, रेफाच्च परं ककारः वर्तते। तर्हि रेफककारयोर्मध्ये स्वरः न वर्तते, अतः ततः पूर्वं यः अकारः वर्तते तस्य गुरुसंज्ञा भविष्यति।
तर्हि तादृशस्य गुरुसंज्ञकस्य वर्णस्य अपि मात्रा द्वयं भवति। तर्हि यदि गणनां वयं कुर्मः तस्य वर्णस्यापि मात्रा द्वयं भवति। तर्हि तद् आदाय एव अत्र वर्णनं विहितं वर्तते। वार्णिक यानि छन्दांसि भवन्ति तदनुगुणं तु तत्र वर्णानां परिगणना भवति। मात्रिकछन्दस्सु मात्राणां गणना भवति। यथा ह्रस्ववर्णस्य एकमात्रा, दीर्घवर्णस्य मात्राद्वयं भवति। तथा च गुरुवर्णः यः संयोगपरकः यः ह्रस्ववर्णः अस्माभिः गुरुसंज्ञकः विहितः तस्यापि मात्राद्वयं भवति। तर्हि एवं प्रकारेण मात्रिकछन्दानां परिगणना भवति, तथा च वार्णिकछन्दानां परिगणना व्यवस्था आचार्यैः कृता वर्तते। शिक्षायामपि एतद् विषये वर्णितमस्ति। एकमात्रो भवेत् ह्रस्वः, द्विमात्रो दीर्घ उच्यते, त्रिमात्रस्तु पृथक् ज्ञेयो व्यञ्जनं चार्धमात्रिकम्। एकवारं वदामः सर्वे मिलित्वा एव, एतत् अनुष्टुप् छन्दसि एव वर्तते। एकमात्रो भवेत् ह्रस्वः, द्विमात्रो दीर्घ उच्यते, पृथक् ज्ञेयो व्यञ्जनं चार्धमात्रिकम्। यत् उपरि विवरणं विहितम् अस्ति तदेव अस्मिन् श्लोके अपि अस्ति। एकमात्रः भवेत् ह्रस्वः। ह्रस्वः एकमात्रः, यत्र एकमात्रा भवति तादृशः वर्णः ह्रस्वः उच्यते। द्विमात्रः दीर्घ उच्यते। द्विमात्रा यत्र भवति तादृशः वर्णः दीर्घ उच्यते। त्रिमात्रस्तु यथा वेदेषु एव अस्य अत्यधिकतया प्रयोगः भवति। प्लुतवर्णस्य प्रायः वेदेषु एव प्रयोगः भवति। तर्हि तादृशस्य प्लुतवर्णस्य त्रिमात्रा भवति। अन्यच्च व्यञ्जनं च अर्धमात्रिकम्। व्यञ्जनम् अर्धमात्रिकं भवति। व्यञ्जने अर्धमात्रा भवति। वयं यदा व्यञ्जनस्य उच्चारणं कुर्मः तर्हि अपि वयं पश्यामः यत् तथा वदन्ति यत् अस्माकम् अत्र यत् नाडी भवति तद् यदा नाडी एकवारं यदा स्फुरणं करोति तस्मिन् समये एकमात्रायाः उच्चारणं भवेत्। यदा नाडी द्विधा स्फुरति तस्मिन् समये दीर्घ वर्णस्य उच्चारणं करणीयं। यदा च नाडी त्रिवारं स्फुरति तर्हि तदा प्लुतस्य उच्चारणं भवति। एवं तत्र शिक्षायां वर्णनं विहितं वर्तते। अन्यच्च व्यञ्जनम् अर्धमात्रिकं भवति। अर्धमात्रिकम् इति उच्यते स्वररहितं यद् व्यञ्जनं भवति तस्य अर्ध मात्रायां, यथा एकस्यां मात्रायां यावान् कालः तत्र अपेक्षितः भवति तद् अपेक्षया अर्धः कालः व्यञ्जने अस्माभिः योजनीयः इति नियमः तत्र वर्तते। तर्हि एकमात्रा भवेत् ह्रस्वः, द्विमात्रो दीर्घ उच्यते, त्रिमात्रस्तु पृथक् ज्ञेयो व्यञ्जनं चार्धमात्रिकम्। एवं रूपेण वार्णिकमात्रिकयोः अत्र व्यवस्था विहिता वर्तते। वयम् अग्रे पूर्वरूपः भवति। तर्हि यद् पूर्ववर्णः भवति तदनुगुणमेव तस्य वर्णनं भवति। यतोहि एकादेशः भवति, स पृथक्तया न परिगण्यते। तर्हि अस्माकम् अद्यतनीयविषये यत् छन्दः निर्धारितं वर्तते तदनुगुणं वयम् अनुसरामः। अनुष्टुप्छन्दः वर्तते। तर्हि तस्य व्युत्पत्तिः अनु सततं स्तुभ्यते इति अनुष्टुप् सरस्वती। अनुष्टुप् इत्यस्य अर्थः भवति सरस्वती। तर्हि अनु सततं, सततम् इति निरन्तरं यस्य वयं स्तवनं कुर्मः तर्हि तादृशी देवी सरस्वती देवी भवति। यतोहि विद्यायाः देवी अपि सरस्वती एव वर्तते। तर्हि यदि वयं विद्यां पठामः तर्हि सरस्वती देव्याः पूजनं तु भवत्येव। तर्हि तस्य परिचयः सामान्यरूपेण अयं वर्तते। अनुष्टुप्छन्दसः प्रत्येकं चरणे 8 अक्षराणि भवन्ति। तर्हि प्रत्येकं चरणे अत्र 4 चरणानि भवन्ति। तर्हि 4 चरणेषु प्रथमचरणे 8 अक्षराणि, द्वितीयचरणे 8 अक्षराणि, तृतीयचरणे च 8 अक्षराणि, चतुर्थे अपि 8 अक्षराणि, आहत्य 32 अक्षराणि एतस्मिन् छन्दसि भवन्ति। तर्हि अनुष्टुप्छन्दसः प्रत्येकं चरणे 8 अक्षराणि भवन्ति। आहत्य 4 चरणेषु 32 अक्षराणि। तर्हि अत्र गुणनं कृतं वर्तते।
अष्टस्य चतुर्सङ्ख्यया। तर्हि एवम् आहत्य 32 अत्र अक्षराणि भवन्ति। तस्य लक्षणं प्रायः सर्वैः श्रुतमेव अस्ति। प्रायः अत्र अध्यापकाः एव सन्ति अस्मिन् छन्दसि श्लोकनिर्माणमपि कृतवन्तः स्युः। तर्हि पुनरपि एकवारं पुनः स्मारणं कृत्वा वयम् अग्रे चलामः। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघु पञ्चमं द्वे चतुष्पादयो ह्रस्वं सप्तमं दीर्घमन्ययोः। तर्हि एतद्विषये श्लोके षष्ठं गुरुः ज्ञेयम्। तर्हि अन्वयः अपि अत्र प्रदत्तः वर्तते, यतोहि सम्यक्तया अन्यच्च सहजतया अवबोधः भवेत् एतदर्थं। तर्हि श्लोके सर्वत्र षष्ठं गुरुः ज्ञेयम् इति अन्ते वर्तते। तर्हि श्लोके अस्मिन् श्लोके अनुष्टुप् छन्दसि सर्वत्र सर्वेषु चरणेषु यावन्ति चरणानि अत्र भवन्ति तेषु सर्वेषु चरणेषु षष्ठं यद् षष्ठः यः वर्णः भवति अथवा षष्ठम् अक्षरं गुरुः ज्ञेयम्। यतोहि गुरु इति पदम् अक्षरस्य विशेषणं वर्तते, अतः अत्र नपुंसकलिङ्गे गुरुशब्दः गुरुपदं वर्तते। तर्हि षष्ठम् अक्षरं गुरुः ज्ञेयम्। पुनः पञ्चमं लघु सर्वत्र सर्वेषु चरणेषु पञ्चमं अक्षरं लघु ज्ञेयम्। अत्र किञ्चित् क्रोस् आगमिष्यति द्विचतुष्पादयोः। यतोहि यदि षष्ठं गुरुः पञ्चमं लघु एषः नियमस्तु प्रायः सर्वेषु चरणेषु भविष्यति, तत्र किमपि अपवादः नास्ति। किन्तु द्विचतुष्पादयोः सप्तमं ह्रस्वम्। द्वितीयं यत् चरणं वर्तते अथवा द्वितीयः यः पादः वर्तते तस्मिन् पादे यः सप्तमः वर्णः अस्ति सः सप्तमः वर्णः ह्रस्वः भविष्यति, लघुः भविष्यति। तर्हि द्वितीयचरणे तथा च चतुर्थचरणे यः सप्तमः वर्णः अस्ति सः ह्रस्वः, तथा च अन्ययोः अवशिष्टयोः। तर्हि द्वितीयं तथा च तृतीयं चरणं त्यक्त्वा अन्ये द्वे चरणे अवशिष्टे प्रथमः तृतीयः। प्रथमं तृतीयं च यत् चरणं वर्तते तस्मिन् चरणे यः सप्तमः वर्णः वर्तते सः सप्तमः वर्णः दीर्घः ज्ञेयम् अस्माभिः ज्ञातव्यम्। तर्हि अयम् अत्र नियमः अस्ति। अग्रे तर्हि एतादृशी अत्र पादव्यवस्था विहिता वर्तते, यतोहि सरलतया सहजतया अवबोधः भवेत्। तर्हि वर्णः अत्र प्रथमचरणं द्वितीयचरणं तृतीयचरणं चतुर्थचरणम्। अन्यच्च इदमपि लक्षणं विहितं वर्तते। श्रुतबोध पुस्तकं नामकम् एकं पुस्तकम् अस्ति, तस्मिन् पुस्तके एतत् अस्य लक्षणं विहितं वर्तते। यतोहि अनुष्टुप् छन्दसः यतोहि छन्दसः अनुष्टुप् छन्दसः बहवः भेदाः भवन्ति। तेषु भेदेषु अयं कश्चन भेदः श्लोकनामकः कश्चन भेदः वर्तते। तस्य भेदस्य इदं लक्षणम् अस्ति पूर्वं यद् अस्माभिः पठितम्। इदमपि पद्यरूपेण अपि अनुष्टुप छन्दः केचन वदन्ति। तर्हि तस्य लक्षणम् एतादृशं विहितमस्ति। पञ्चमं लघु सर्वत्र सप्तमं द्वे चतुर्थयोः षष्ठं गुरुर्जानीयात् एतत् पद्यस्य लक्षणम्। प्रायः अभिप्रायस्तु यत् अस्माभिः पूर्वं पठितं पूर्वस्मिन् पद्ये यः अभिप्रायः अस्माभिः पठितः सः एव अभिप्रायः अस्यापि पद्यस्य वर्तते। तर्हि एतादृशम् अत्र एषा पादव्यवस्था अस्ति। पञ्चमः वर्णः प्रथमचरणे अपि लघु भविष्यति, द्वितीयचरणे अपि लघु भविष्यति, तृतीयचरणे अपि लघु भविष्यति, चतुर्थचरणे अपि। तर्हि सर्वत्र इति तत्र लक्षणं प्रदत्तमस्ति। सर्वत्र सर्वेषु चरणेषु पञ्चमः वर्णः लघु भविष्यति। पुनः षष्ठे गुरुः भविष्यति। सर्वेषु चरणेषु षष्ठः वर्णः गुरुः भविष्यति। पुनः सप्तमवर्णे प्रथम तथा च तृतीयचरणे गुरुः भविष्यति, द्वितीये तथा च चतुर्थचरणे लघुः भविष्यति। एतत् साधारणम् एतस्य लक्षणं वर्तते। यतोहि लक्षणम् अनुगुणमेव वयं पुनः एतस्मिन् पद्यनिर्माणं वयं कर्तुं प्रभवामः। तदर्थं लक्षणं तु प्रथमदृष्ट्या आवश्यकमेव
तर्हि एतद् लक्षणमस्ति अग्रे एतानि अस्य छन्दसः उदाहरणानि भवन्ति। माता शत्रुः पिता वैरी न बालो न पाठितः न शोभते सभा मध्ये हंस मध्ये बको यथा। मिलित्वा वदामः द्विवारम्। माता शत्रुः पिता वैरी येन बालो न पाठितः न शोभते सभा मध्ये माता शत्रु हंस पिता मध्ये वैरी बको येन यथा। बालो न पठ्येत् माता शत्रु पिता वैरी येन बालो न पाठितः सभा मध्ये हंस कितना भाग गया। मध्ये बको यथा। हाँ। तर्हि एतद्विषये लो उसको करो ग्रुप हाँ पढ़ते हैं। तर्हि एतद्विषये यद् अस्माभिः लक्षणं पठितं तस्य लक्षणस्य अत्र संघटनं वर्तते। अरे जो हमने लक्षण पढ़ा था उस लक्षण को हमने यहाँ पर थोड़ा बहुत घटा करके इस तरीके से सरलता से समझ में आ जाए कि श्लोकों में हम जो लक्षण पढ़ा है उस कैसे यूज होता है। उसके लिए यहाँ पर ये कलर में कलरिंग की गई है। जैसे माता शत्रु पिता वैरी तरी अत्र अष्टाक्षराणि तु सन्ति एव। मा एकम अक्षरम ता शत्रु तरी चत्वारि अक्षराणि पुनः पिता वैरी तरी पंच षट् सप्त अष्ट तरी प्रथम चरणे तु अष्टवर्णाः सन्ति। पुनः द्वितीय चरणे अपि अष्टवर्णाः सन्ति यतोहि एन बालो इति चत्वारि अक्षराणि तथा च न पाठितः इत्यपि चत्वारि अक्षराणि अत्रापि चत्वारि अक्षराणि भवन्ति। तर्हि आहत्य अष्ट अष्ट तर्हि न न षोडश प्रथम द्वितीय चरणयोः षोडश अक्षराणि सन्ति। पुनः तृतीय चरणे अपि अक्षराणि पुनः चतुर्थे चरणे अपि अष्ट अक्षराणि एवं आहत्य 32 अक्षराणि। तर्हि तत्र नियमः आसीत् श्लोके षष्ठं गुरु ज्ञेयम्। तर्हि षष्ठम् अक्षरं यः षष्ठम् अक्षरं वर्तते ता पा अन्यच्च भा को चतुर्षु चरणेषु एतानि अक्षराणि गुरुसंज्ञकानि सन्ति। तथा च सर्वत्र लघु पंचमम्। तर्हि पंचमम् अक्षरं किं किम् अस्ति अत्र लि न स ब। तर्हि एतानि अक्षराणि लघूनि सन्ति यतोहि नियमानुगुणम् अत्र अस्य लघु संज्ञा भवति। पुनः अष्टमम् अक्षरं सप्तमम् अक्षरं यतोहि प्रथमे तथा च द्वितीय चरणे सप्तमम् अक्षरं कीदृशं भवति गुरुः भवति। तथा च द्वितीय चरणे तथा च चतुर्थ चरणे सप्तमं लघु भवति। तर्हि एतत् लक्षणानुगुणम् अत्र तस्य लक्षणम् अत्र घटितं वर्तते। तर्हि अतः अस्य छन्दसः नाम किम् अस्ति अनुष्टुप् इति अस्य नाम भवति यतोहि लक्षणं पूर्णतया अत्र संघटितं भवति। अग्रे चलामः। यतोहि अनुष्टुप् छन्दसि प्रायः रामायणस्य रचना संजाता पुनः महाभारतस्य अपि रचना संजाता अन्यच्च पुनः पुराणानामपि प्रायः अनुष्टुप् छन्दसि एव वर्तते। रघुवंशस्य प्रथम सर्गः अपि अनुष्टुप् छन्दसि एव वर्तते। तर्हि एतादृशं यतोहि एतत् सर्वमुखोद्गतं छन्दः वर्तते। प्रायः एतस्मिन् छन्दसि सर्वे एव स्वस्वरचनां कर्तुं प्रभवन्ति। अन्य च सरलम् अस्ति यतोहि अत्र एतानि त्रीणि अक्षराणि परित्यज्य अन्येषाम् अक्षराणां विषये किमपि नियमः न विहितः वर्तते। अतः वयम् अत्र रचनां कर्तुं सरलताम् अनुभवामः। तर्हि एतदपि अस्य उदाहरणानि भवन्ति। एकवारं वदामः। शैले शैलेन माणिक्यं मौक्तिकं नागते गते साधौ सर्वत्र बुद्धिहीनं सिद्ध्यन्ते कार्याणि मनोरथैः।
सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। तर्हि अत्रापि सर्वत्र एतस्य छन्दसः लक्षणं सङ्घटते। यतोहि शैले शैले न माणिक्यम् अर्थं तु प्रायः सर्वे जानन्ति एव। मौक्तिकं न गजे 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 मौक्तिकं न भवति। सर्वत्र साधवः न हि सर्वेषु स्थलेषु अथवा सर्वत्र साधवः न भवन्ति। चन्दनं न वने वने प्रत्येकस्मिन् वने चन्दनं न भवति। तथैव सर्वत्र साधवः न भवन्ति। अयमेव अस्य श्लोकस्य अभिप्रायः। अन्यच्च द्वितीय श्लोकस्य उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। उद्यमेन एव कार्याणि सिद्ध्यन्ति न मनोरथैः। मनोरथैः कार्याणि केवलं मनोरथैः कार्याणि न सिद्ध्यन्ति। तस्य कृते परिश्रमः आवश्यकः भवति। अयमेव अस्य श्लोकस्य अभिप्रायः। न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। सुप्तस्य सिंहस्य मृगाः सुप्तस्य सिंहस्य मुखे न हि प्रविशन्ति। कदापि प्रवेष्टुं न शक्नुवन्ति। यतोहि स्वयमेव कथं यमराजस्य मुखे प्रवेशः कुर्यात्। कश्चन जनः स्वयमेव कथं यमराजमुखे प्रवेशं प्राप्नुयात् इति तु न भवति। तर्हि सिंहः अपि राजा भूत्वा अपि परिश्रमं करोति। तर्हि अयमेव अस्य अभिप्रायः वर्तते। तर्हि एतत् विषये तु प्रायः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगत्। तर्हि वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं जगद्गुरुं कृष्णम् अहं वन्दे। तर्हि अयमेव अत्र अभिप्रायः वर्तते। एकवारं पुनः यतोहि छन्द कार्यशालायाः इदमेव प्रयोजनं गानम् अपि वयं अत्र कर्तुं प्रभवामः। एकवारं पुनः एतस्य सर्वस्य उच्चारणं कुर्मः मिलित्वा। शैले शैले नारायणस्य मौक्तिकं न गजे गजे सर्वस्य उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। तर्हि अधुना अनुष्टुप् छन्दः अत्र समाप्तिं गतः वर्तते। तर्हि अधुना आर्या छन्दसि गणानुगुणं पादव्यवस्था। यतोहि वृत्तरत्नाकर छन्दोमञ्जरी तथा च छन्दसूत्रम् इत्यादिषु ग्रन्थेषु यल्लक्षणं वर्तते तदनुगुणं तस्य लक्षणस्य समाहित यः रूपः अस्ति तस्य अत्र विवरणम् अत्र कृतं वर्तते। तर्हि इदं तु छन्दोमञ्जर्यानुगुणमेव इदं लक्षणं वर्तते। तर्हि लक्ष्मैतत् सप्तगणा गोपेता भवन्ति नेह विषमेजः। षष्ठोऽयं यश्च न लघु वा प्रथमे अर्धे नियतम् आर्यायाः। षष्ठे द्वितीयदलपरके नले मुखलाश्च सयति पदनियमः। चरमे अर्धे पञ्चमके तस्मादिह भवति षष्ठेलः। प्रायः इदं लक्षणं न शृणुमः। प्रायः यस्या प्रथमे न आर्यायाः यस्याः पादे प्रथमे आम्। तर्हि किञ्चित् एतदपि वयम् अत्र किञ्चित् परिशीलयामः। इमं लक्षणमपि अत्र वयं परिशीलयामः। तर्हि सप्तगणाः तथा तु मात्रिकछन्दसः गणाः न भवन्ति, किन्तु अत्र मात्रानुगुणम् अत्र गणः आचार्येण विहितः वर्तते। तर्हि अत्र सप्तगणाः भवन्ति। मात्रानुगुणं सप्तगणः, वर्णानुगुणं सप्तगणाः न सन्ति। यथा यमाता राजभानसलगाः यत्र यगण मगण एतादृशाः ये गणाः विहिताः वर्तन्ते, निश्चितसङ्ख्याकाः लघुगुरुयुताः ये तत्र गणाः विहिताः वर्तन्ते, तादृशम् अत्र गणः न वर्तते, अपि तु अत्र मात्रानुगुणं गणः वर्तते। तर्हि सप्तगणाः भवन्ति। तर्हि एकं द्वितीयं तृतीयं चतुर्थं पञ्च षट् सप्त एते सप्तगणाः भवन्ति। एते सप्त अपि गणाः
चातुर्मात्रिकाः भवन्ति। सर्वेषु गणेषु चतुर्मात्राः, चार मात्राएं सभी गणों में होती हैं। केवल जो सातवां गण है उसमें 6 मात्राएं होंगी, क्योंकि गोपेता लक्ष्म लक्ष्म इति लक्षणम एतत् सप्तगणाः, एतत् एतस्याः आर्यायाः सप्तगणाः भवन्ति गोपेताः। गुरुणा उपेताः गोपेताः। गुरु अत्र भविष्यति एव, पूर्वार्धे उत्तरार्धे च गुरु अन्ते भविष्यति एव। तर्हि गोपेताः, तर्हि अत्र यदि वयं पश्यामः तर्हि षाण्मात्रिकः गणः सप्तमः यः षाण्मात्रिकः गणः वर्तते तदर्थमेव सञ्जातं, यतोहि तत्र एकः गुरुवर्णः योजितः वर्तते, क्योंकि वहां पर एक हमने गुरु और जोड़ दिया। चार मात्राएं तो पहले से निश्चित थी, सप्तगणाः गोपेताः, तो सब में गुरु नहीं लगेगा, केवल सातवें वाले में गुरु ऐड हो जाएगा, तो वहां पर 6 मात्राएं हो जाएगी और सब में जितने बचे हुए हैं उनमें 4 मात्राएं ही रहे। न इह विषमे जह भवति, इह अस्मिन् छन्दसि विषमे विषम पादाः के सन्ति अत्र? प्रथमः तृतीयः पंचमः सप्तमः, ये विषम गणाः सन्ति। ये जो विषम गण है, क्योंकि गणित में तो हम जानते हैं सब कि विषम संख्या है सम संख्या, उसी दृष्टि से यहाँ पर भी हमें देखना है कि विषम संख्याओं के हिसाब से, और सम संख्या वाले केवल 2, 4 और 6 ये सम संख्या वाले गण हैं, और जो बचे हुए हैं 1, 3, 5 और 7 ये विषम संख्या वाले। तो विषम संख्याओं में जो है जगण नहीं होना चाहिए। जगण का मतलब मध्य गुरु, उभयत्र लघुवर्णः भवति मध्ये च गुरुवर्णः भवति, तादृशः जगणः एतेषु विषमेषु पादेषु जगणस्य प्रयोगः न भवेत्। एतद् अतिरिच्य तस्य प्रयोगं वयं कर्तुं शक्नुमः। अवशिष्टाः के गणाः भवन्ति अत्र? द्वितीयः, चतुर्थः, षष्ठः, एतेषु गणेषु वयं जगणस्य प्रयोगं कर्तुं शक्नुमः। पुनः तत्र अयमपि द्वितीयः नियमः विहितः, षष्ठोऽयं जश्च न लघु वा। षष्ठे गणे षष्ठः यः चातुर्मात्रिकः गणः भवति तत्र अवश्यमेव जगणस्य अथवा नगणस्य प्रयोगः अवश्यमेव करणीयः। तो यहाँ पर जो छठा वाला जो गण है, मात्रा वाला जो गण है, वहां पर जो है हमें जगण का या नगण का, नगण इति सर्वलघु, सर्वलघु यह गणः अस्ति तस्य प्रयोगः अवश्यमेव भवेत् इति आचार्य नियमः। तो वहां पर नगण या जगण का प्रयोग अवश्य ही होना चाहिए। प्रथमे अर्धे, प्रथमे इति पूर्वार्ध, क्योंकि यहाँ 4 चरण नहीं बांटे, उन्होंने केवल पूर्वार्ध और उत्तरार्ध ही माने। तो पूर्वार्ध में इस तरीके से और उत्तरार्ध में भी यही सेम नियम रहेगा। उत्तरार्ध में भी ऊपर वाला जो पूर्वार्ध वाला है वही नियम रहेगा, बस यहाँ पर छठे में केवल एकः लघुवर्णः भविष्यति। अत्र केवलम एकः एव लघुवर्णः भविष्यति। तर्हि उपरि पूर्वार्धे कति मात्राः भविष्यन्ति? 30 मात्राः। पूर्वार्धे 30 मात्राः भविष्यन्ति, उत्तरार्धे च 27 मात्राः भविष्यन्ति। यदि वयं गणनां कुर्मः तर्हि उपरि पूर्वार्धे 30 तथा च उत्तरार्धे 27, आहत्य 57 मात्राः अस्मिन् लक्षणे भवन्ति। 57 मात्राएं इसमें होगी। ऊपर वाले में 30 और नीचे वाले में 27। क्योंकि 27 इसलिए होगी क्योंकि हम यहाँ पर केवल एक ही लघु लगाएंगे। एक लघु लगाएंगे तो संख्या घट जाएगी, क्योंकि ऊपर में जो है 4 हो रहे थे, 4 में से 3 घट जाएंगे, 1 बचेगा। तो इस तरीके से 30 हो रही थी, 30 में से हम 3 कम कर देंगे तो वैसे ही 27 बच जाएंगे। तो इस तरीके से दोनों को मिला करके इसमें जो है 57, क्योंकि इसमें चरमे अर्धे षष्ठे लघ, चरमे अर्धे इति उत्तरार्धे षष्ठे लघु भवति। षष्ठम अक्षरम केवलम एकः एव लघुवर्णः भवति षष्ठे गणे। तर्हि आहत्य एवं 57 अत्र मात्राः भवन्ति, यतोहि अयं मात्रिक छन्दः वर्तते। तर्हि एवं कृत्वा यतोहि द्विमात्रा उच्यते, दीर्घस्य द्विमात्रा उच्यते, तर्हि मात्राद्वयं, तर्हि एवं आहत्य यथा यस्याः अत्र यकारः संयोगपरकः वर्तते, अतः दीर्घः अस्ति, तर्हि दीर्घस्य मात्राद्वयं, श्या इति मात्राद्वयं, तर्हि एकं गणम् अत्र विहितम। यहाँ एक गण बन गया, क्योंकि यह जो है दीर्घ है, दीर्घ की 2 मात्राएं होती है और श्या भी दीर्घ है,
तो इस तरीके से चार मात्राओं का एक गण बन जाता है, तो यस्याह एक गण बन जाएगा। प्रथमे में भी जैसे देखेंगे प्र थ में, तो प्र भी ह्रस्व है, थ भी ह्रस्व है और में जो है दीर्घ है। इस तरीके से प्रथमे भी जो है एक गण बन जाएगा, चार मात्राओं का एक गण। पादे भी चार मात्राओं का एक गण है, क्योंकि पा दीर्घ है, एकारस्य दीर्घः वर्तते, अतः पादे अपि मातृकगणम् एकं मातृकगणं तत्रापि भवति। स्पष्टं? तर्हि अग्रे चलामः। तर्हि आर्याछन्द एतत्तु आचार्यानुगुणं वृत्तरत्नाकरे यथा लक्षणं विहितं भवति तदनुगुणं तल्लक्षणम् अस्ति। किन्तु प्रायः उभयत्र समानता एव वर्तते। यदि वयम् अत्रापि पश्यामः चेत् 57 एव अक्षराणि भवन्ति। प्रथमे पूर्वार्धे 30 तथा च उत्तरार्धे 27 अक्षराणि भवन्ति। यतोहि यस्याः प्रथमे पादे 12 मात्रास्तथा द्वितीयेऽपि 18, द्वितीये चतुर्थके 15 सार्या। तर्हि यस्याः प्रथमे पादे 12 मात्राः, 12 मात्राः प्रथमे पादे, तर्हि 12 मात्राणां प्रथमः पादः भवति। द्वितीय पादे पुनः तथा तृतीयेऽपि 12 मात्राः एव भवन्ति। प्रथमे पादे 12 मात्राः, तथैव तृतीये अपि 12 मात्राः भवन्ति। पुनः 18 द्वितीये, द्वितीयः यः पादः भवति तत्र 18 अक्षराणि भवन्ति। अन्यच्च अवशिष्टः पादः कः? चतुर्थपादः, तत्र 15 अक्षराणि भवन्ति। तर्हि वयं गणनां कुर्मः, प्रायः 57 एव भविष्यन्ति। यतोहि प्रथमः पादः, द्वितीयः पादः 12, 18, पुनश्च द्वितीयः उत्तरार्धः यः भवति तत्रापि 12, 15 एवं आहत्य 27 अक्षराणि उत्तरार्धे तथा च 30 अक्षराणि पूर्वार्धे भवन्ति। तर्हि आहत्य 57 अक्षराणि अत्रापि भवन्ति। तदेव लक्षणमस्ति, किन्तु तत्र वैशिष्ट्यम् अयमेव वर्तते प्रथमलक्षणे, यतोहि तत्र मात्रायाः निश्चितता वर्तते। यत् षष्ठे गणे जगणः भवेत् अथवा न गणः भवेत्, भिन्नः कश्चन गणः तत्र वयं प्रयोक्तुम् अस्माकं स्वातन्त्र्यं न वर्तते, किन्तु अत्र स्वातन्त्र्यम् अस्ति। यतोहि अत्र वयं कर्तुं शक्नुमः, तथा किमपि अस्मिन् लक्षणे किमपि तथा न विहितं वर्तते। यस्याः प्रथमे पादे 12 मात्राः तथा द्वितीयेऽपि 18, द्वितीये चतुर्थके 15 सार्या, एवं रूपेण अस्य लक्षणम् अत्र विहितमस्ति। गानम् अत्र तु 12 मात्रायां प्रथमः विरामः, पुनः 18, पुनः 12, पुनश्च 15 यतिः भविष्यति। सामान्यरूपेण अयं यति नियमः। तर्हि तथैव वयम् उच्चारणं कुर्मः। यस्या पादे प्रथमे 12 मात्रास्तथा तृतीये 18, द्वितीये चतुर्थके 15 सार्या। एक बार उच्चारणं कुर्मः। प्रायः एवं रूपेण एव अस्य उच्चारणं भवति, यतोहि यति नियमः अत्र निश्चिततया न भवति अत्रैव, यतोहि गानानुगुणम् अत्र यति नियमः वयं परिवर्तयितुं शक्नुमः। तर्हि प्राय प्रसिद्धरूपेण इदमेव अस्य गानशैली वर्तते। तर्हि एकवारं पुनः कुर्मः। यस्या पादे प्रथमे 12 मात्रास्तथा द्वितीये 18, द्वितीये चतुर्थके 15 सार्या। तर्हि अस्य किञ्चित् विवरणं सरलतया सहजतया वयम् अवगच्छामः, तदर्थं विहितं वर्तते। तर्हि मात्राः प्रथमपादे 12 मात्राः भविष्यन्ति, द्वितीयपादे 18, तृतीयपादे 12, चतुर्थपादे 15, तर्हि आहत्य 57 अत्र मात्राः भविष्यन्ति। तर्हि अत्र ह्रस्व वर्णस्य एकमात्रा भविष्यति, दीर्घवर्णस्य मात्राद्वयं भविष्यति। अयम् अत्र गणना भवति। यथा अत्र गणना अपि कृता वर्तते सारल्यार्थम् एकवारं वदामः। आपरितोषात् विदुषां न साधु मन्ये प्रयोग विज्ञान बलवदपि शिक्षितानाम् आत्मन्य प्रत्ययं चेतः। एकवारं पुनः।
आपरितोषात् विदुषाम् न साधु मन्ये प्रयोग विज्ञानम् बलवदपि शिक्षिताः आत्मन्यप्रत्ययं चेतः। तर्हि प्रथमः पादः अस्ति, द्वितीयः प्रथमपादे द्वादशमात्राः। यतोहि आ इत्यस्य मात्राद्वयं दीर्घवर्णः अस्ति। गणनां कुर्मः सर्वेपि मिलित्वा। प इत्यत्र एकमात्र रि एकमात्रिकः, तो शा द्विमात्रिकः, वि एकमात्रिकः, दु एकमात्रिकः, शा अपि द्विमात्रिकः। तर्हि आहत्य द्वादशमात्राः प्रथमचरणे विद्यन्ते। तर्हि द्वितीयपादे द्वितीयचरणे न साधु मन्ये प्रयोग विज्ञानम्। न इति ह्रस्वः, तर्हि एकमात्रिकः, सा द्विमात्रिकः दीर्घः अस्ति, पुनः धु ह्रस्वः अस्ति, लघु अस्ति, अतः एकमात्रिकः। म संयोग कारणात् दीर्घः वर्तते, संयोगे गुरु संयोगपरकः, संयोगः परे यस्य तादृशः यः पूर्ववर्णः अस्ति सः गुरुसंज्ञकः भवति। तर्हि मकारः अपि गुरुसंज्ञकः, तर्हि तस्यापि मात्राद्वयं भविष्यति। मन्ये एकारः, तर्हि मात्राद्वयं। प्र एकमात्रा, यो द्विमात्रिकः, ग एकमात्रिका द्विमात्रिका, यतोहि अत्रापि संयोगः वर्तते। ज्ञ यतोहि जकारः यकारः ञकारः इति मिलित्वा ज्ञ इति पदं, ज्ञ इति वर्णः निष्पत्ते संयुक्तवर्णेषु अस्य परिगणना भवति। तर्हि तत् कारणात् यत् पूर्ववर्ती यः वर्णः वर्तते वि, तदपि ह्रस्वः भविष्यति। न इति दीर्घः, यतोहि मकारकारणात्, अन्यच्च एवं बलवदपि एवं आहत्य 18 अक्षराणि द्वितीयपादे भविष्यन्ति। पुनः तृतीयपादे अपि तथैव, यतोहि बलवदपि एते सर्वे ह्रस्ववर्णाः सन्ति। अत्र सर्वत्र अकारः वर्तते, पि इत्यत्र इकारः, सोऽपि ह्रस्वः वर्तते। शिक्षितानां सि इति क्षकारणात्, यतोहि ककारः षकारः इति वर्णद्वयं मिलित्वा क्ष इति वर्णः निष्पद्यते। तर्हि तत्कारणात् सि इति दीर्घः भविष्यति। ता इति अपि दीर्घः, ना इति अपि दीर्घः, एवं आहत्य 12 मात्राः। पुनः आत्मन्य प्रत्ययं चेतः, आ स्वयमपि दीर्घः वर्तते, पुनः अपि दीर्घता आगच्छति संयोगकारणात्। तर्हि अत्र तु म इति दीर्घः, न्य इति कारणात्। पुनः प्र इति अपि प्रकारणात् यकारः दीर्घः, य इति कारणात् प्र इति दीर्घः संयोगकारणात्। यं चेतः चे अस्ति एव, तकारः अपि दीर्घः अस्ति। एवं आहत्य अत्र 15 मात्राः भवन्ति। तर्हि आहत्य 57 मात्राः अस्मिन् सम्पूर्णे छन्दसि वर्तन्ते। तर्हि स्पष्टता अस्ति एव प्रायः। यदि वयं अस्मिन् छन्दसि यदि वयं निर्माणं कुर्मः तर्हि तदर्थं छन्दलक्षणम् आवश्यकम्। मकारः, यतोहि मकारस्यैव अनुस्वारः भवति, तर्हि चकारः तथा च मकारः संयुक्तवर्णौ एव सञ्जातौ। तर्हि तत्कारणात् यकारः अत्र दीर्घः सञ्जातः वर्तते। यतोहि मकारः अस्ति, मकारात् परं मध्ये स्वरः न विद्यते। स्वरः न विद्यते चेत् तत्र संयुक्तता आगच्छति। संयुक्तकारणात् पुनः ततः पूर्वं यः ह्रस्ववर्णः भवति स दीर्घः उच्यते। प्रायः अत्र स्पष्टता अस्ति। एकवारं गानं कुर्मः। आपरितोषात् विदुषां न साधु मन्ये प्रयोग विज्ञानम् बलवदपि शिक्षितानाम् आत्मन्यप्रत्ययं चेतः। अर्थं तु प्रायः सर्वे जानन्ति। अभिज्ञान शाकुन्तलस्य इदं पद्यं वर्तते। यतोहि बलवदपि शिक्षितानाम् आत्मनि अप्रत्ययः, चेतः आत्मनि अप्रत्ययः भवति। एवं रूपे अप्रत्ययं भवति। एवं रूपेण अत्र वर्णनं विहितं वर्तते। यतोहि नटि विदूषकयोः मध्ये यदा वार्तालापः भवति तस्मिन् प्रसङ्गे एव अयं श्लोकः तत्र वर्तते। सूत्रधारः एव वदति एतत् आपरितोषादिति। अग्रे चलामि। तर्हि आर्यछन्दसः अन्यानि अपि उदाहरणानि सन्ति। एकवारं वदामः मिलित्वा एव। अज्ञः सुखमाराध्यः सुखदं विशेषज्ञः
ज्ञानचतुर्वेदार्थं ब्रह्म रञ्जयति ग्रामतरुणं तरुण्या नवमण्डुलमण्डले पश्यन्त्या भवति मुक्तिकरा मलिनावगच्छन्। तर्हि उपरितनं यत् पद्यं वर्तते तत् नीतिशतकस्य वर्तते। यतोहि अज्ञः सुखम् आराध्यः, यतोहि अज्ञः यः भवति ब्लैंक पेपर भवति, ब्लैंक पेपर भवति चेत् तत्र वयं किमपि उट्टङ्कितुं शक्नुमः, तर्हि तत्र किमपि लेखितुं शक्नुमः, अतः सुखं सुखरूपेण तम् आराधयितुं शक्नुमः। किन्तु विशेषज्ञः भवति तत्र पूर्णमेव पुरतः एव लिखितं भवति, तर्हि तत्र अधिकः प्रयासः शिक्षकैः न करणीयं भवति। पुनः ज्ञानलव दुर्विदग्धं, किन्तु यत्र ज्ञानस्य लवः, लवः इति कणः यत्र भवति तत् दुर्विदग्धः, सः जनः दुर्विदग्धः भवति, बहु कठिनतया सः अवगच्छति। तर्हि तदर्थम् उक्तं ब्रह्मापि नरं न रञ्जयति। तर्हि ज्ञानलव दुर्विदग्धं नरं ब्रह्मापि न रञ्जयति, न अवबोधयितुं शक्नोति। यतोहि यदि वयं किमपि वदिष्यामः ततः पूर्वमेव उत्तरम् आगमिष्यति, अतः तस्य बोधः कठिनः भवति। तर्हि एवं रूपेण तत्र वर्णनमस्ति। अन्यच्च इदं पद्यमपि श्रुतवन्तः स्युः काव्यप्रकाशे, गुणीभूतव्यङ्ग्यप्रसङ्गे इदं पद्यम् आगच्छति मध्यमकाव्यस्य उदाहरणरूपेण। तर्हि ग्रामतरुणं तरुण्या नवमण्डुलमञ्जरी सनाथकरं पश्यन्त्या मुहुः नितरां मलिना मुखच्छाया। तर्हि एवं रूपेण अत्र एकः नायकः वर्तते, अन्यच्च सः तरुणः वर्तते, ग्रामस्य श्रेष्ठनायकः वर्तते। सा तरुणी च तं स्निह्यति अथवा तस्मिन् तस्य स्नेहः प्रेम वर्तते। तर्हि तदर्थं सा दत्तसङ्केता भवति, किन्तु तत्र न गच्छति। तदर्थं सा इदं श्लोकं तत्र तस्मिन् प्रसङ्गे इदं पद्यं लिखितं वर्तते। अग्रे चलामः। अधुना आर्या छन्दसः नवभेदाः सन्ति। अस्मिन् प्रसङ्गे अहं न गच्छामि, यतोहि समयः अपि न्यूनः वर्तते। केवलं परिचयं दत्त्वा अहम् अग्रे गच्छामि। तर्हि के भेदाः भवन्ति अत्र? पथ्या, विपुला, चपला, मुखचपला, जघनचपला, उपगीतिः, उत्गीतिः, आर्यागीतिः। तर्हि अत्र केवलं वर्ण परिवर्तनम् अथवा अक्षराणां परिवर्तनं, पाद परिवर्तनमेव अत्र विशिष्टरूपेण वयं द्रष्टुं शक्नुमः। यतोहि पथ्या छन्दसि किं भवति? प्रथमगणत्रय विरतिः, दलयोः उभयोः प्रकीर्तिता पथ्या। उभयोः दलयोः प्रथमगणत्रय विरतिः। प्रथमगणेषु कति अक्षराणि आगमिष्यन्ति? 12 अक्षराणि। 12 अक्षरात् परं यदि विरामः भवति तर्हि पथ्या छन्दः भविष्यति। आर्यायाः यः प्रथमः भेदः वर्तते तस्य नाम पथ्या भविष्यति। प्रथमगणत्रय विरतिः, प्रथमगणत्रयात् परं यदि विरतिः आगमिष्यति पूर्वार्धे उत्तरार्धे च, तर्हि तत्र पथ्या छन्दः भविष्यति। तर्हि विपुला छन्दः कुत्र? तर्हि गणत्रयम् आदिमं गणत्रयं संलङ्घ्य शकलयोः द्वयोः, शकलयोः इति खण्डयोः, द्वयोः खण्डयोः, पूर्वार्ध तथा च उत्तरार्ध खण्डयोः द्वयोः गणत्रयम् आदिमं संलङ्घ्य, उल्लंघ्य, उसको छोड़ करके, आदि वाले 3 गणों को छोड़ करके यदि आगे की तरफ विराम होता है तो वहां विपुला छंद है। केवल विराम कारणात् छंद भेदद्वयं भवतः, पथ्या तथा च विपुला। विराम कारण प्रथमं तु विरामः 12 मात्रासु भवति पथ्या छन्दसि, किंतु विपुला छन्दसि किं भवति? 12 के बाद यदि विराम होता है तो विपुला छंद। तो ऐसे छंद जहां मिलेंगे तो उस हिसाब से हम उसका नाम आर्या के वेदों के हिसाब से दे सकते हैं। चपला में ये होता है कि दलयोः द्वितीय तूर्यो गणो जकारो यत्र तु चपला। यत्र जिस आर्या में दलयोः द्वितीय तूर्यो, दोनों दलों में, दोनों दल मतलब पूर्वार्ध और उत्तरार्ध में, तो दूसरे में और चौथे गण में, दूसरा प्रत्येक चरण का दूसरा और चौथा जो गण होता है, क्योंकि 4 गण होंगे इस तरीके से यदि गिनेंगे तो 63 अक्षरों में 7 गण होंगे। 7 में से जो दूसरा और चौथा गण होगा उसमें जगण होना जरूरी है। यदि जगण होता है दूसरे और चौथे वर्ण में, चालाकी से हम उसको बनाते हैं, तो वहां पर चपला ये आर्या का भेद होता है।
फिर इसी प्रकार मुख चपला में अब यहाँ पर जो है पहला पाद तो जो है आपका चपला वाला आ जाएगा, जो चकार वाला। दूसरे और चौथे पाद, तूर्यों का मतलब होता है चौथा। दूसरे और चौथे पाद में जो जगण है, यदि वो पहला वाला पूर्वार्ध यदि चपला वाला हो, उत्तरार्ध यदि आपका सेम वाला आर्या छंद वाला हो, तो वहां मुख चपला छंद होता है। कि जहां पहले में तो चपला वाला लक्षण घटता हुआ दिखाई दे, किंतु जैसे उपजाति छंद में तो ऐसा ही होता है, इंद्र वज्रा उपेंद्र वज्रा का जहां पर मिला जुला है उसको उपजाति बोलते हैं। तो यहाँ पर भी वही है, मुख चपला उसको कहेंगे जहां पहले वाले पाद में चपला का लक्षण घट रहा हो और उत्तरार्ध में आर्या वाला सामान्य लक्षण घट रहा हो, तो वहां पर होता है मुख चपला। जघन चपला में जो है अब उल्टा करना है कि पहले में जो है प्राक प्रतिपादितम अर्धे प्रथमे, पूर्वार्ध में जो है आर्या वाला लक्षण घटना चाहिए और प्रथमे तरे चपलाया, दूसरा उत्तरार्ध में चपला का घटे सामान्य रूप से। हाँ, तो जैसे उसमें चपला वाले में था उससे विपरीत मुख चपला में था, उससे विपरीत करना है बस। जो वहां ऊपर चपला था नीचे आर्या था, अब यहाँ क्या आ जाएगा, ऊपर आर्या आ जाएगा नीचे चपला आ जाएगा, तो उसका नाम हो जाएगा जघन चपला। और गीति को हम विस्तार से पढ़ेंगे क्योंकि हमारे उसमें लगा हुआ। और उपगीति आर्या अपरार्ध तुल्य दलद्वये प्राहु उपगीति। अब यहाँ उत्तरार्ध जो है आर्या का जो उत्तरार्ध होता है 12-15, दोनों पादों में 12-15 होगा तो वहां उपगीति होगा। 12-15 पूर्वार्ध में भी 12-15 हो और उत्तरार्ध में भी यदि 12-15 का लक्षण घटता हुआ दिखाई देता है तो वहां उपगीति। और उद्गीति जो होता है आर्या सकल द्वितीय विपरीते पुनः इहोद्गीति ही। अब जो नीचे उत्तरार्ध वाला पाद है वो पहले वाले में आ जाए और जो पूर्वार्ध वाला है वो नीचे वाले में आ जाए, तो 12-18 वाला उत्तरार्ध बने और 12-15 वाला यदि पूर्वार्ध होता है तो उल्टा। हाँ, तो वो उद्गीति हो जाएगी कि 12-18 उत्तरार्ध 12-15 पूर्वार्ध, ये उद्गीति का लक्षण है। और आर्या गीति का ये है कि आर्या जैसे छंद हमने बोला है पूरा लक्षण वही का सेम रहेगा, उसमें एक्स्ट्रा जो है एक गुरु और जुड़ जाएगा। आर्या प्राग दलम अंत्य अधिक गुरु, अधिक गुरु एक एक्स्ट्रा गुरु वहां पर जोड़ देना। गुरु का मतलब दीर्घ वर्ण, दीर्घ वर्ण जोड़ेंगे तो वहां दोनों पादों में पूर्वार्ध में भी दीर्घ जोड़ना है और उत्तरार्ध में भी दीर्घ जोड़ना, तो 4 वर्ण बढ़ जाएंगे तो 57-61 वर्णों का जो होगा हाँ आर्या गीति होगा। और आर्या जो सिंपल होगा वो 57 भेदों वाला होगा, हाँ 1 वाला। बस इतना यही भेद है। यदि वयं पश्यामः अन्यच्च कालो अश्वो वहति अग्रे गीति छन्दः। परिचयः गीति एकं मात्रिकं छन्दः वर्तते। मात्रिकम् इदमपि यतोहि वयं तत्र नाम तु पठितवन्तः गीति इति, गीति उपगीति उद्गीति आर्या गीति, एवमेव चपला मुख चपला जघन चपला गीति एवं रूपेण तत्र भेदः भवति। हाँ, तर्हि एवं रूपेण तत्र भेदः भवति। तर्हि गीति छन्दे किं भवति, तर्हि तस्य वयं विस्तृततया तत् छन्दं वयं पठामः। गीति एकं मात्रिकं छन्दः विद्यते, अस्य प्रथमे तृतीये च पादे 12 मात्राः भवन्ति। प्रथमे तथा च तृतीय पादे, प्रथमः यः पादः भवति तथा च यः तृतीयः पादः भवति। तर्हि प्रायः आर्यायाः सामान्य लक्षणमपि इदमेव वर्तते, यदि प्रथमे तथा च तृतीये 12 मात्राः भवन्ति, द्वितीये चतुर्थे च 18 मात्राः भवन्ति। तर्हि 18 इत्युक्ते पहले वाला पाद जो पूर्वार्ध है सिंपल आर्या का पूर्वार्ध, यदि पूर्वार्ध में भी वही हो और उत्तरार्ध में 12-18 हो तो वहां पर जो है गीति छंद होता है। उसमें कोई चेंज नहीं कि ऊपर भी 12-18 नीचे भी 12। जैसे उद्गीति में क्या था कि उससे विपरीत था, उत्तरार्ध के हिसाब से उपगीति था, तो यहाँ केवल 12-18। तर्हि छंदो लक्षणम आर्या पूर्वार्ध समम द्वितीयमपि यत्र भवति साधुगते छंदो विदस्तदानीं गीतिं तां प्राक्तना हि भाषन्ते। तर्हि साधुगते इति संबोधनं वर्तते, यत्र आर्या पूर्वार्ध समम द्वितीयमपि भवति। आर्यायाः पूर्वार्ध समम, आर्यायाः यः पूर्वार्धः वर्तते तत्सदृशः एव यदि द्वितीय अपि पादः भवति चेत् तदानीं तस्मिन् समये यदा एतद् लक्षणं पूर्णतया संघटते तर्हि तस्मिन् समये प्राक्तनाः ये पूर्वाचार्याः सन्ति ते आचार्याः छन्दोविदः छन्दः विदन्ति इति छन्दोवित्। तर्हि छन्दोविदः तां गीतिं हि भाषन्ते। एतादृशं यत्र लक्षणं भवति तस्य नाम किमस्ति, गीतिः इति नाम वर्तते। अग्रे चलामः।
तर्हि एतद् लक्षणम् अन्यैः आचार्यैः अपि कृतं वर्तते। तर्हि तद् लक्षणम् अत्र लिखितम् अस्ति। प्रायः लक्षणं समानमेव वर्तते, तत्र किमपि भेदः नास्ति। एषा पादव्यवस्था अस्ति। गीतिछन्दसः एषा पादव्यवस्था। प्रथमपादे 12 मात्राः भवन्ति, द्वितीयपादे 18, पुनः तृतीयपादे 12, 18 सेम् 12 18 12 18 एवं रूपेण अस्य पादव्यवस्था वर्तते। तर्हि गीतिछन्दसः उदाहरणानि। तर्हि अत्र तु भवन्तः द्रष्टुं शक्नुवन्ति। एकवारं गानं कुर्मः। केशववंशजगीतिः लोकमनोहरिणहारिणी जयति। मिलित्वा केशववंशजगीतिः लोकमनोहरिणहारिणी जयति। गोपीमान विमोचिनी दिव्यकायनास्तया। मिलित्वा पुनः केशववंशजगीतिः लोकमनोहरिणहारिणी गोपीमानग्रन्थे विमोचिनी दिव्यगायनास्तया। तर्हि अत्र यदि वयं पश्यामः, तर्हि प्रायः चतुर्षु पादेषु यद् लक्षणे विहितानि यानि याः मात्राः वर्तन्ते, तदनुगुणमेव अत्र पादव्यवस्था वर्तते। अतः अत्र गीतिछन्दः भवति। अग्रे एकम् उदाहरणमस्ति, तदनन्तरं गीतिछन्दसः उदाहरणानि एतदपि वदामः तस्मिन्नेव लये। मधुरं वीणारम्भा पञ्चमसुभगश्च कोकिला गीतिपौरवधूनां मधुना कुसुमायुधं प्रबोधयति। एक बार हम पुनः रंगेण पञ्चमसुभगश्च गीतिपौरवधूनां मधुना कुसुमायुधं प्रबोधयति। तर्हि एवं रूपेण गीतिछन्दसः लक्षणम् अस्माभिः पठितं, तथा च आर्याछन्दसः अनुष्टुप्छन्दसः। तर्हि एतद् लक्षणानुगुणं भवन्तः अस्मिन् कर्मणि निर्माणकर्मणि वयम् अभ्यासं कर्तुं शक्नुमः। तर्हि अत्रैव अत्र तर्हि अस्य छन्दसः वीणायाः रणितं रणितम् इति भवति ध्वनिः। वीणायाः यत् रणनं वर्तते तद् मधुरम् अस्ति। पुनः पञ्चमसुभगश्च पञ्चमसुभगेन सुभगयुक्तः सुन्दरः कोकिलायाः आलापः वर्तते, ध्वनिः वर्तते। पुनः पौरववधूनां गीतिः, पौरवस्य कुरुवंशस्य ये वध्वः सन्ति तेषां या गीतिः वर्तते, सा गीतिः मधुना मधुना इति वसन्तमाध्यमेन कुसुमायुधं, कुसुम एव आयुधं यस्य, कुसुम इति पुष्पं, पुष्पमेव आयुधं शस्त्रं यस्य, तर्हि कामदेव, कुसुमायुधः भवति कामदेव। कुसुमायुधं हि प्रबोधयति जागरयति, अयं भावः अस्य श्लोकस्य वर्तते। तर्हि अत्रैव समापनं। कूपन लेकर के भोजन के लिए जाना है।